सर्वेषां मङ्गलमयं भवतु। अद्य सप्तमश्रेण्यां कृते संस्कृतपुस्तकस्य प्रथमपाठः पठिष्यामः। अस्माकं विषयः अस्ति गङ्गा। अहं गानं करोमि, शृण्वतु। गङ्गा ब्रह्मकमण्डलं प्रतिगता विष्णोः पदनिर्गता। गङ्गा स्वस्य जटान्तिके प्रभुरयं स्नेहेन धत्ते शिवः। भस्मात्तं किल ये गतः सगरजास्ते तरिता गङ्गाया। गङ्गायै च भगीरथो भुवि ददौ दीपं तदा श्रद्धया। गङ्गायास्तु विनिर्गतः बहु नदः सिञ्चन्ति भूमिं ततः। गङ्गायाः सलिलं पिबन्ति सततं श्रद्धान्विताः मानवः। गङ्गायां जलजन्तवो बहुविधाः कुर्वन्ति वासं मुदा। गङ्गे त्वं प्रणमामि सादरं महं लोकोपकारे रताम्। संस्कृतेन अर्थ विष्णोः पदनिर्गता गङ्गा ब्रह्मकमण्डलं प्रतिगता। अयं प्रभु शिवः स्वस्य जटान्तिके गङ्गा स्नेहेन धत्ते। कपिलमुनेः अभिशापात् जे सगरवंशीय भस्मत्वं गताः भगीरथेन स्वर्गात् भूमौ गङ्गामानीय गङ्गया ते तारिताः। तदा श्रद्धया दीपं ददौ। गङ्गायां बहुनद्यः विनिर्गताः भूमिं सिञ्चन्ति। श्रद्धान्विताः मानवाः सततं गङ्गाया जलं पिबन्ति। बहुविधाः जलजन्तवः आनन्देन गङ्गायां वासं कुर्वन्ति। लोकोपकारे रतां हे गङ्गे अहं सादरं त्वं प्रणमामि। मातृभाषाय अनुवाद। ଯେଉଁ ପବିତ୍ରମୟୀ ଗଙ୍ଗା ପ୍ରଭୁ ବିଷ୍ଣୁଙ୍କର ପାଦରୁ ନିର୍ଗତ ହୋଇ ସୃଷ୍ଟିକର୍ତ୍ତା ବ୍ରହ୍ମାଙ୍କ କମଣ୍ଡଳୁ ଆଡ଼କୁ ଯାଇଥିଲେ, ଯେଉଁ ଗଙ୍ଗାଙ୍କୁ ପ୍ରଭୁ ଶିବ ସ୍ନେହରେ ନିଜ ଜଟାରେ ଧାରଣ କରିଥିଲେ, କପିଳମୁନିଙ୍କ ଅଭିଶାପରୁ ସାଗରବଂଶୀୟ ରାଜାମାନେ ଭସ୍ମତ୍ୱ ଲାଭ କରିଥିଲେ, ସେମାନଙ୍କୁ ଶାପମୁକ୍ତ କରି ଉଦ୍ଧାର କରିବା ପାଇଁ ଯେଉଁ ଗଙ୍ଗାଙ୍କୁ ସେହି ବଂଶର ଶ୍ରେଷ୍ଠ ରାଜା ଭଗୀରଥ ମର୍ତ୍ତ୍ୟକୁ ଆଣିଥିଲେ, ସେତେବେଳେ ଶ୍ରଦ୍ଧାର ସହିତ ଯେଉଁ ଗଙ୍ଗାଙ୍କୁ ଦୀପ ପ୍ରଦାନ କରାଯାଇଥିଲା, ଯେଉଁ ଗଙ୍ଗାରୁ ବହୁ ନଦୀ ବାହାରି ଭୂମିକୁ ସିଞ୍ଚନ କରୁଛନ୍ତି, ଯେଉଁ ଗଙ୍ଗାର ପବିତ୍ର ଜଳକୁ ମାନବମାନେ ଶ୍ରଦ୍ଧାର ସହିତ ପାନ କରନ୍ତି, ଯେଉଁ ଗଙ୍ଗାରେ ବିଭିନ୍ନ ପ୍ରକାର ଜଳଜନ୍ତୁ ବାସ କରୁଛନ୍ତି, ଲୋକ ଉପକାର କରିବା ସର୍ବଦା ରତ ଥିବା ସେହି ଗଙ୍ଗାଙ୍କୁ ସାଦର ପ୍ରଣାମ କରୁଛି। संस्कृतेन भावार्थ। इयं गङ्गा गङ्गा नदी विष्णोः भगवान् विष्णुदेवस्य पदात् पदस्थानात् निर्गता प्रवाहिता ब्रह्मकमण्डलं ब्रह्मणः कमण्डलं प्रतिगता प्रति आगतवती। अयं प्रभु शिवः स्वस्य निजस्व जटान्तिके जटमध्ये यां गङ्गां स्नेहेन स्नेहकारणेन धत्ते धारण करोति। ये सगरजाः सगरराजवंशजनाः कपिलऋषेः अभिशापकारणतः भस्मत्वं गता प्राप्तवन्तः, ते सगरवंशजाः गङ्गाया गङ्गानदीद्वारा तारिता शापमुक्ताः अभवत्। तदा तस्मिन् समये भगीरथः सगरवंशस्य उद्धारकपुत्रः श्रद्धया श्रद्धाकारणतः भुवि पृथिव्यां गङ्गायै गङ्गादेव्यै दीपं ददौ दीपदानं कृतवान्। गङ्गायाः गङ्गानदीतः बहुनद्यः बहुनदीविशेषाः विनिर्गताः उत्पतिताः। या भूमिः पृथिवीं जलद्वारा सिञ्चन्ति सेचनं कुर्वन्ति। श्रद्धान्विता मानवः श्रद्धायुक्ता मनुष्याः गङ्गायाः सलिलं गङ्गानद्या जलं सततं सदा सर्वदा पिबन्ति पानं कुर्वन्ति। गङ्गाया गङ्गानदीमध्ये बहुविधाः अनेकप्रकाराः जलचरजीवाः जलचरजीवाः मुद्दा आनन्देन वासं कुर्वन्ति निवासं कुर्वन्ति। गङ्गे हे गङ्गादेवी
लोकोपकारे रतां लोकानाम् उपकारे तत्परं त्वां सादरम् आदरपूर्वकम् अहं प्रणमामि नमस्कारं करोमि।